अथ त्रयोविंशोऽध्यायः। मिथुनराशेः मृगशिरा नक्षत्रस्य चतुर्थचरणम्। शिव उवाच अथ वक्ष्याम्यहं देवी चतुर्थचरणं तथा मृगशिरो नाम नक्षत्रं तस्य पूर्वं च सञ्चितम्। अवन्ती पुरतो देवी दक्षिणे क्रोशपञ्चके पुरं तच्चैव विख्यातं केशवं नाम शोभनम्। वसत्येको हि देवेशी ब्राह्मणो वेदपारगः किशोरशर्मा विख्यातो मृतगेहे प्रभुज्यते। कष्टेनैव महादेवी व्ययं कुर्यादिने दिने धनं च बहुधा कृत्वा पुण्यकर्म न कारयेत्। ततो भ्रातुः कनिष्ठस्य भागं नैव ददौ च सः त्रिकोटिप्रमितं द्रव्यं स्वगृहे चैव सञ्चितं। द्रव्यस्यैव विभागाय मरणं ब्राह्मणोपरि कृतं भ्रात्रा कनिष्ठेन द्रव्यं तस्मै न दत्तवान्। एवं बहुतिथे काले किशोरः समृतस्तु वै गतो वै नरके घोरे युगान्येकोनविंशतिम्। पुनः कर्मवशात् देवी गर्धभत्वमजायते। वृकयोनिस्ततो जातो मानुषत्वं भवेत् पुनः। मध्यदेशे वरारोहे पुत्रो नैव प्रजायते। कन्यका बहवो गर्भा विनश्यन्ति वरानने। पूर्वजन्म कृतं कर्म भुज्यते देवी मानवैः। इह लोके वरारोहे पुण्यं पापं च पूर्वजम्। भ्रातुस्तस्य कनिष्ठस्य मरणं जन्म जन्मनि तदुद्देशेन भो देवी तस्माद् रोगश्च जायते। तस्य पापस्य शुद्धिं च शृणु देवी प्रयत्नतः। गायत्री मूलमन्त्रेण लक्षजाप्यं च कारयेत्। गृहवित्तषडंशं च पुण्यकार्यं च कारयेत्। गायत्री जातवेदेन त्र्यम्बकेन तथैव च लक्षत्रयं जपं चैव दशवर्णाः प्रदापयेत्। हवनं विधिवत् कुर्यात् तर्पणं मार्जनं तथा। सवर्णस्य वरारोहे सूर्यं कुर्यात् प्रयत्नतः। फलपञ्चप्रमाणेन द्विगुणं चन्द्रमेव च। रौप्यस्यैव प्रकुर्यात् यथा शास्त्रं प्रपूजयेत्। मन्त्रेणानेन भो देवी दद्याद्विप्राय तद्वयम्। श्रीं ह्रीं मार्तण्डभैरवाय स्वाहा। सूर्यदेव महाभाग त्रैलोक्यतिमिरापः मम पूर्वकृतं पापं क्षम्यतां परमेश्वर। श्रीं श्रीं सोमाय स्वाहा। सौम्यरूप महादेव मन्त्रराजद्विजोत्तम मम पूर्वकृतं पापं ओषधीश क्षमस्व मे। ततश्च ब्राह्मणान् पूज्य भोजयित्वा विसर्जयेत्। एवं कृतेन सन्देहो विद्वान् पुत्रोऽभिजायते। रोगा सर्वे क्षयं यान्ति नात्र कार्या विचारणा। इति त्रयोविंशोऽध्यायः।